नमस्कार। अद्य मानव संसाधन विकास मंत्रालयेन प्रायोजितायां ई पाठशालायां भवतां समेषां छात्राणां मित्राणां च हृदयेन स्वागतं व्याहरामि। अयि भो मित्राणि, अद्य ज्योतिष गणितम् अधिकृत्य यत् खलु पत्रं वर्तते पञ्चमं पत्रं सूर्य सिद्धान्तस्य पूर्वार्धम् एवं च यः खलु पाठः वर्तते त्रयस्त्रिंशः पाठः राशिद्यासूनां ज्ञानम् अस्य व्याख्यानं मया अत्र क्रियते। वस्तुतः पाठस्यास्य अध्ययनात् पूर्वं यानि मुख्योद्देश्यानि सन्ति तेषाम् एव चर्चा मया अत्र संक्षेपेण क्रियते। अर्थात् पाठस्यास्य अध्ययनेन केषां केषां उद्देश्यानां परिपूर्तिः भविष्यति इत्यस्य ज्ञानम् अपेक्षते पाठस्यास्य अध्ययनात् पूर्वम्। यत् खलु प्रथमम् उद्देश्यं वर्तते राशिद्यासूनां परिचयज्ञाने प्रवीणाः भविष्यन्ति छात्राः। अयि भो मित्राणि, लग्नानयनार्थं मुख्यत्वेन राशिद्यासूनां ज्ञानम् आवश्यकं भवति। अतः इदमेव मतम् आवश्यकं मत्वा ये छात्राः वस्तुतः प्रकृतपाठं पठिष्यन्ति ते छात्राः राशिद्यासूनां परिचयज्ञाने प्रवीणाः भविष्यन्ति। राशिद्यासूनां भेदावगमने दक्षाः भविष्यन्ति छात्राः। तदनन्तरं यत् खलु अपरम् उद्देश्यं वर्तते निरक्षराशिद्यासूनां साधने समर्थाः भविष्यन्ति एवञ्च स्वदेशीयराशिद्यासूनामपि साधने पटवः भविष्यन्ति। निरक्षोदयासूनां शोदयासूनां च आनयने चतुराः भविष्यन्ति छात्राः। राशिद्यासूनां खगोलीय स्थित्यवगमने दक्षाः भविष्यन्ति। अर्थात् खगोले येषां राशिद्यासूनां स्थितिः कीदृशी वर्तते इत्यस्यापि प्रतिपादने वस्तुतः छात्राः दक्षाः भविष्यन्ति। अयि भो मित्राणि, पाठस्यास्य स्वरूपं मया अत्र समुपस्थाप्यते। ज्योतिषशास्त्रं खगोलीयपिण्डानां पदार्थानाञ्च शास्त्रमस्ति। खगोलस्थानां ग्रहाणां नक्षत्राणां तारासमूहाणाम् उल्कादीनां बहुविधानां खगोलीयभौगोलीयपिण्डानां दर्शनम् अध्ययनं विश्लेषणञ्च शास्त्रेऽस्मिन् क्रियते। वस्तुतस्तु ब्रह्माण्डेऽस्मिन् असङ्ख्यकाः तारकाः सन्ति। एतेषां तारकाणां समूहा एव नक्षत्राणि भवन्ति तथा नक्षत्राणां समूहाः राशयः भवन्ति। एतानि नक्षत्राण्यपि खगोले सर्वत्र प्रसरितानि सन्ति। भारतीयखगोलशास्त्रे भूकेन्द्रिकखगोलस्य संकल्पना अस्माकं प्राचीनाचार्यैः कृता। यत्र सर्वे ग्रहाः नक्षत्राणि राशयश्च स्वस्ववेगेन प्रवहवायुना वा भूमिं परितः भ्रमन्ति। एतेषु सर्वेषु सूर्यस्य सर्वाधिकं महत्तात् खगोले यस्मिन् क्षेत्रे सूर्यः परिभ्रमति तत्रस्थानां नक्षत्राणां राशीनां च विशेषसंज्ञा गणना च जायते। सूर्यस्य भ्रमणमार्गः क्रान्तिवृत्तसंज्ञको भवति तथा क्रान्तिवृत्तसंज्ञके अस्मिन् क्षेत्रविशेषे द्वादशराशयः सप्तविंशतिनक्षत्राणि च स्थापितानि सन्ति। पूर्वपूर्वक्रमेण भ्रमन् सूर्यः एतेषां राशीनां नक्षत्राणां च भोगं करोति। वस्तुतः राशिस्तु नक्षत्रसमूहरूपः भवति तथा नक्षत्रेषु स्वगतेः अभावो भवति। यथा नामादेव ज्ञायते नक्षरतीति नक्षरतम्। तथापि एतेषां समेषां नक्षत्राणाम् अर्थात् सम्पूर्णक्रान्तिवृत्तस्य एकस्मिन् दिवसे प्रवहवायुना किं भवति यत् पूर्णभ्रमणः जायते। अर्थात् भूपृष्ठस्थानां जनानां क्षितिजे सामान्यस्थित्याम् एते द्वादशराशयः आयान्ति च। अस्मिन् पाठे राशिद्यासूनां विषये पठामः। वस्तुतः शाब्दिकव्युत्पत्त्या जायते यद् राशीनाम् उदयासवः इति राशिद्यासवः। अत्र सर्वप्रथमं राशिविषये वयं जानीमः यत् राशयस्तु क्रान्तिवृत्ते भवन्ति। तदनन्तरं
उदय विषय जानी महत यदा कोपी खगोलीय पिंडः अस्माकं छिद्यात् उपरि आगच्छति तत्र संलग्नो वा भवति तस्य दर्शनं च जायते तदा अशौ पिंडः उदितः अंशवश्च कालसंबंधिताः भवन्ति तथा कालमापने प्रयुक्ताः भवन्ति अतः एते नाडीवृत्त संबंधिताः भवन्ति। एवं प्रकारेण राशि उदयासूनां संबंधः क्रांति क्षितिज नाडीवृत्तैः सह वर्तते अर्थात क्रांतिवृत्तीयश्च राशेः क्षितिजे उदये नाडीवृत्तानुसारेण अश्वात्मके माने यावन्मितः कालः व्यतीतः भवति तावन्मितः कालः तस्य राशेः उदयासवः भवन्ति अर्थात राशुदयासव संज्ञको भवति। राशुदयासु कालोपि क्षेत्रभेदेन द्विविधो भवति प्रथमं तावत् निरक्षराशुदयासवः तदनन्तरं स्वराशुदयासवः अर्थात् स्वदेशोदयासवः। निरक्षराशुदयासु कालः निरक्षदेशाभिप्रायिको भवति निरक्षदेशीयवृत्तम् अर्थात् नाडीवृत्तं भूमध्यस्थवृत्तमपि भवति अतः मूलाधाररूपेण सामान्यत्वेन च निरक्षोदयासूनां साधनं क्रियते यद्यपि क्रान्तिवृत्तं षष्ट्युत्तरत्रिशतांशात्मकं भवति तथा वृत्तेस्मिन् द्वादशराशयः भवन्ति अतः प्रत्येकस्य राशेः क्षेत्रात्मकमानं तुल्यं त्रिंशद् अंशात्मकं भवति तथापि प्रत्येक राशेः अश्वात्मकोदयकालः तुल्यः न भवति इति आश्चर्यकारकः विषयः। वस्तुतः क्रान्तिवृत्तं नाडीवृत्तोपरि तिरश्चीनं भवति तथा कालसङ्गणना च नाडीवृत्तात् क्रियते अतः राशीनाम् उदयासुमानं भिन्नं भिन्नं भवति। निरक्षक्षितिजात् साक्षदेशीयानां क्षितिजमपि भिन्नं भवति अतः तत्र राशेः उदयकालः निरक्षोदयकालादपि भिन्नो भवति। निरक्षराश्युदयमानमेव आधारीकृत्य वस्तुतः स्वदेशीयानां राश्युदयासूनां साधनं गणितविधिना क्रियते यत्र विभिन्न स्थित्यनुरोधेन पलभा चरखण्डयोः साहाय्येन लब्धफलस्य धनार्णसंस्कारः निरक्षोदयमाने क्रियते चेत् स्वोदयमानं प्राप्यते। अयि भो छात्राः अस्मिन् पाठे वस्तुतः बहूनि पारिभाषिकपदानि वर्णितानि सन्ति येषां वर्णनं पाठस्यास्य अध्ययनात् पूर्वं मया अत्र क्रियते वस्तुतः पारिभाषिकपदानां साहाय्येन पाठेऽस्मिन् रुचिः भविष्यति एवं च पाठस्यास्य ज्ञानं छात्राः सारल्येन कर्तुं समर्थाः भविष्यन्ति। अयि भो मित्राणि यत् खलु प्रथमं पदं वर्तते त्रिज्या त्रिराशिज्या इति त्रिज्या अर्थात् नवत्यंशानां ज्या त्रिज्यायाः त्रि चतुः त्रि अष्टमितं कलात्मकं मानं भवति महद्वृत्तानां व्यासार्ध एव त्रिज्या भवति। तदनन्तरं यत् खलु अपरं पदं वर्तते अहोरात्रवृत्तम् अहश्च रात्रिश्च तयोः समाहाररूपम् अहोरात्रवृत्तं भवति। अहोरात्रवृत्तं लघुवृत्तसंज्ञकं भवति तथा च अस्य व्यासार्धं द्विज्या भवति ध्रुवस्थानात् द्विज्या व्यासार्धेन अस्य संरचना जायते। तदनन्तरम् अपरं पदं वर्तते निरक्षचितिजं निरक्षकमध्यात् नवत्यंशैः निर्मितं वृत्तं निरक्षचितिजं भवति अस्यापरं नाम उन्मण्डलवृत्तमपि वर्तते सूर्यसिद्धान्तादिग्रन्थेषु वर्णितं वर्तते इदं वृत्तं पूर्वापरस्वस्तिकद्वययोगगतं याम्युत्तरध्रुवस्थानद्वयगतं च भवति। तदनन्तरं वर्तते अशुः अशुः कालस्य मापकविशेषः वर्तते यतोहि नाडीवृत्तमेव कालवृत्तम् अस्ति अतः अस्य स्थितिः नाडीवृत्ते भवति। एकस्मिन् वृत्ते वस्तुतः 660,000 एकस्मिन् पले च वस्तुतः असवः भवन्ति इति। तदनन्तरं वर्तते स्वक्षितिजम् वस्तुतः स्वखमध्यस्थानात् नवत्यंशव्यासार्धेन विरचितं वृत्तं स्वक्षितिजवृत्तं भवति
इदमृतम पूर्वापर स्वस्तिक द्वयगतम याम्युत्तर समस्थान द्वयगतम च भवति। अनेन इव प्रकारेण द्विज्या विषये वयं जानीमः क्रांतिमण्डलं किं भवति एते सर्वे जानन्ति एव। अनेन प्रकारेण वस्तुतः पाठेस्मिन् नाडीमण्डलस्यापि चर्चा वर्तते, अतः नाडीमण्डलस्य किं स्वरूपं भवति इति सर्वे जानन्ति एव। अयो छात्राः, वस्तुतः पाठेस्मिन् के विषयाः निर्धारिताः सन्ति, निवेशिताश्च सन्ति इत्यस्य वर्णनम् अत्र वृत्तचित्रानुरोधेन मया क्रियते। वस्तुतः उदयासूनां भेदद्वयं प्राप्यते, निरक्षरास्युदयासवः स्वदेशीयरास्युदयासवश्च। तदनन्तरं निरक्षरास्युदयासूनां वा निरक्षरास्युदवासवानुरोधेन वस्तुतः पलभाचरखण्डादीनां संसाधनं कृत्वा स्वरास्युदयासवः आगच्छति। अस्य संसाधनार्थं यत् खलु सूत्रं दत्तमस्ति भगवन् भास्करेण सूर्यसिद्धान्ते त्रिभद्युकरणार्धगुणाः स्वाहोरात्रार्धभाजिताः क्रमादेकद्वित्रिभज्यास्तच्चापानि पृथक् पृथक् स्वाधोधा परिशोध्योऽथ मेषाल्लङ्कोदयासवः। अर्थात् अस्य किं स्वरूपं भवति पश्यन्तु। एकरासे हे ज्या त्र्याणां राशीनां द्विज्या अर्थात् परमाल्पद्विज्या गुण्या, एकरासे हे द्विज्या च भाजिता। अनेनैव प्रकारेण राशिद्वयस्य ज्या अपि परमाल्पद्विज्या गुण्या, द्विराशिद्विज्या च भाज्या, तथा त्र्याणां राशीनां ज्या त्रिज्या परमाल्पद्विज्या गुण्या तथा च परमाल्पद्विज्या एव भाज्या। अत्र यानि भागफलानि प्राप्यन्ते तानि चापे परिवर्तितानि कर्तव्यानि। तत्र प्रथमलब्धि लङ्कादेशे अर्थात् निरक्षदेशे मेषराशेः उदयासुमानं भवति। द्वितीयलब्धि तः प्रथमालब्धि विशोध्या तर्हि यल्लभ्यते तत् लङ्कायां वृषराशेः उदयासुमानं भवति। तथा च तृतीयलब्धेः द्वितीयलब्धिः यदा विशोध्यते तदा निरक्षदेशे मिथुनराशेः उदयासवः प्राप्यन्ते। अर्थात् मेषस्य उदयासुमानं प्रथमचापतुल्यमेव भवति, वृषस्य प्रथमचापरहितद्वितीयचापतुल्यं तथा च मिथुनस्य द्वितीयचापरहिततृतीयचापतुल्यम् उदयासुमानं भवति। अत्र कोपपत्तिः वर्तते सूत्रस्य अस्मिन् प्रसङ्गे वा सूत्रस्य प्रसङ्गे पश्यन्तु। मेषादिराशिसंज्ञकाः क्रान्तिवृत्तस्य द्वादशविभागाः यावता असवात्मकेन कालेन निरक्षक्षितिजे समुद्गच्छन्ति ते असवः तेषां राशीनां निरक्षोदयासवः वा लङ्कोदयासवः भवन्ति। सायनमेषारम्भबिन्दुः अर्थात् वसन्तसम्पातबिन्दुः क्षितिजस्य पूर्वबिन्दौ यदा आगच्छति तस्मात् कालात् सायनमेषराशेः उदयकाल आरभ्यते, तथा वसन्तसम्पातात् क्रान्तिवृत्तस्य त्रिंशदंशाः यदा क्षितिजोर्ध्वस्थाः जायन्ते तत्कालं यावत् सायनमेषराशेः उदयकालो भवति। सूक्ष्मगणनार्थम् असवात्मके माने अस्य गणना क्रियते, अतः अयं कालः मेषराशेः निरक्षोदयासु कालो भवति। एतदनन्तरं क्रान्तिवृत्तस्य अग्रिमत्रिंशदंशानाम् उदये यः कालः व्यतीतः भवति सः सायनवृषराशेः निरक्षोदयकालः भवति। एवमेव प्रकारेण अन्यसायनराशीनाम् उदयासुमानानि भवन्ति एव। एतेषां राशीनां निरक्षोदयकालः भिन्नः भिन्नः भवति। यद्यपि कालज्ञापकं नाडीवृत्तं तु लङ्काक्षितिजे लम्बायमानं भवति, तेन तत्र समेषामपि द्वादशभागानां कलात्मकं मानं तु तुल्यमेव भवितुमर्हति। तर्हि कथम् इदं वैषम्यं समागच्छति? वस्तुतः ग्रहादीनां राश्यादि परिमाणपरिचायकस्य क्रान्तिवृत्तस्य स्थितिः क्षितिजे तिरश्चीना भवति, अतः तद्विभागानां वा तद्विभागरूपाणां द्वादशराशीनां कालात्मकभोगाः भिन्नाः भिन्नाः भवन्ति इति। तेषां राशिसंज्ञकक्रान्तिवृत्तविभागानां कालात्मकभोगसाधनार्थम् आयासः क्रियते।
खगोलीय क्षेत्रानुसारेण क्रांतिमंडले रास्यद्यन्तबिन्दुद्वयो परिगतयोः ध्रुवप्रोतवृत्तयोः अन्तरे नाडीमंडले यच्चापं प्राप्यते तदेव तदराशि संबंधी कलात्मकं निरक्षोदयासु मानं भवति। अस्य साधनार्थं सर्वप्रथमं रास्यन्त क्रांतिज्ञानं आवश्यकं भवति। तदर्थं नाडीक्रांतिवृत्तयोः संपातात् क्रांतिवृत्ते मेषचापांसाः करणः मेषांतगत ध्रुवप्रोतवृत्ते मेषांतक्रांत्यंसाः भुजः तथा च किं क्रियते यत् संपातस्थानात् नाडीवृत्ते ध्रुवप्रोतवृत्तावधि कोटि इत्यस्य चापजात्यक्षेत्रस्य तथा ध्रुवस्थानात् क्रांतिवृत्तीय मेषांतावधि मेषांतदुज्याचापांसः करणः मिथुनान्तदुज्याचापांसः अर्थात् परमाल्पदुज्याचापांसः कोटि तयोः अन्तरे च क्रांतिवृत्ते भुजः इत्यस्य चापजात्यस्य च ज्याक्षेत्रयोः साजात्यात् त्रैराशिकानुपातः क्रियते। यदि मेषांतदुज्याकरणे परमाल्पदुज्याकोटिः लभ्यते तदा मेषचापज्याकरणे किमिति तदा लब्धिः किं भवति यत् लब्धि नाडीवृत्ते मेषोदयासुज्या भवति। अस्याः मेषोदयासुज्यायाः चापं निरक्षदेशे मेषोदयासवः भवन्ति। एवमेव द्विराशिचापांसाः ज्ञातव्याः। तत्र राशिद्वयचापांसाः क्रांतिवृत्ते कर्णः वृषान्तध्रुवप्रोतवृत्ते वृषान्तक्रांत्यंसाः भुजः नाडीवृत्ते च सम्पातात् वृषान्तध्रुवप्रोतावधि कोटिः इत्येकं चापजात्यक्षेत्रं तथा वृषान्तदुज्यांसाः कर्णः मिथुनान्तदुज्यांसाः कोटिः अनयोश्चान्तरे क्रांतिवृत्ते भुजः इत्यपरं चापजात्यक्षेत्रं वर्तते। अनयोः ज्याक्षेत्रयोः समत्वात् त्रैराशिकानुपातः क्रियते। यद्यदि वृषान्तदुज्या परमाल्पदुज्या लभ्यते तदा द्विराशिज्यायां किमिति अत्रोपपत्तिः तु सरला वर्तते। लब्धिः नाडीवृत्ते द्विराशुज्या भवति। अतः अस्यायाः ज्यायाः चापं नाडीवृत्ते द्विराशुदयासवः भवन्ति। अतः द्विराशुद्यासुभ्यः यदि प्रथमराशुदयासवः विशोध्यन्ते तदा द्वितीयराशेः अर्थात् वृषराशेः उदयासवः प्राप्यन्ते। पुनः संपातात् नाडीक्रान्तिवृत्तयोः नवत्यंशमितौ कोटिकर्णौ तथा मिथुनान्तध्रुवप्रोते परमक्रान्त्यंशः भुजः। अपरत्र च भुजस्य अभावात् परमाल्पदुज्या एव कोटिकर्णौ अतः अत्रापि अनुपातः क्रियते। यद्यपि परमाल्पदुज्या परमाल्पदुज्या लभ्यते तदा त्रिज्यायां किमिति अत्र परमाल्पद्विज्या परमाल्पद्विज्या विभाजिते सति शून्यमितं भवति। अतः अनुपातेन नाडीवृत्ते त्रिज्या तुल्या राशित्रयोदयासुज्या प्राप्यते। अस्याः चापानयनं कर्तव्यं तथा एतच्चापतः राशिद्वयोदयमाने विशोधिते सति केवलं मिथुनोदयासवः अवशिष्यन्ते। अत्र एतेषां क्षेत्रमाध्यमेन सन्दर्शनं क्रियते। पश्यन्तु तावत् क्षेत्रमिदं यत् अस्मिन् क्षेत्रे कीदृशं स्वरूपं वर्तते। अत्र नाडीवृत्तमपि वर्तते क्रान्तिवृत्तमपि वर्तते तदनन्तरम् अन्येषां वृत्तानामपि चर्चा वर्तते। शृण्वन्तु अस्मिन् क्षेत्रे सं ना डि व्रि त म श इति नाडीवृत्तं वर्तते। सं मे व्रीमि क शि क इति क्रान्तिवृत्तं वर्तते। अत्र स स नाडीक्रान्तिवृत्तयोः सम्पादद्वयं वर्तते। मे सि अर्थात् मेषान्ताहोरात्रवृत्तं वर्तते सिंहान्ताहोरात्रवृत्तमपि वर्तते। व्रि क इत्युक्ते वृषान्ताहोरात्रवृत्तम् एवं च कर्कान्ताहोरात्रवृत्तं वर्तते। अनेन प्रकारेण अत्र मेषराशिः वृषराशिः मिथुनराशिः तथा च मीनराशिपर्यन्त राशयः वर्णिताः सन्ति तथा च नाडीवृत्ते मेषोदयासवः वृषोदयासवः मिथुनोदयासवः इत्यादयः राशीणाम् उदयासवः वर्णिताः सन्ति। वस्तुतः अनयोः
वस्तुतः राशीनाम उदयासव यद वर्णितं वर्तते तत्तु नवीन वेधानुसारेण एवं च प्राचीन रीत्याम वा प्राचीनानुसारेण वस्तुतः भिन्नं भिन्नं वर्तते। पश्यन्तु तावत् अस्याम सारिण्याम यत् मेषस्य किं स्वरूपं वर्तते, वृषराशेः कियन् मितमानं वर्तते, मिथुनराशेः कियन् मितमानं वर्तते, असवात्मकं फलात्मकम् एवञ्च मिनटात्मकं मानमपि अत्रैव वर्णितं वर्तते। नवीनवेधानुसारेण अस्य कियन् मितमानं वर्तते इत्यस्यापि वर्णनम् अस्यां सारिण्यां वर्णितं वर्तते। तदनन्तरं वस्तुतः स्वोदयसाधनार्थं किं क्रियते इत्यस्य कृते यत् सूत्रं दत्तमस्ति स्वयमेव भगवान भास्करेण अस्य चर्चा मया अत्र क्रियते। खखाष्टयोर्थगोगैका सरस्त्र्यङ्कहिमांसवः स्वदेशचरखण्डोना भवन्तिष्टोदयासवः व्यस्ता व्यस्तरिता स्वै स्वै कर्कटाद्यास्त्रयस्त्रयः उत्क्रमेण सडेवैते भवन्तिष्टा तुलादयः। अर्थात् चेद् श्लोकस्यास्य सरलार्थ क्रियते तदा किं स्वरूपं भवति शृण्वन्तु। निरक्षदेशे मेषादि राशित्रयाणाम् उदयासुमानानि क्रमशः सप्तत्युत्तर षोडशशतमितं पञ्चोनाष्टदशशतमितं पञ्चत्रिंशद् अधिक एकोनविंशतिः अशवात्मकं च भवति। एभ्यः निरक्षोदयासुमानेभ्यः स्वस्थानाभिप्रायिकचरखण्डानां विशोधनेन इष्टस्थानीय मेष वृष मिथुन राशिदयासूनां ज्ञानं भवति। मेषादि राशित्रयाणां निरक्षोदयमानमेव व्युत्क्रमेण कर्कादि राशित्रयाणां निरक्षोदयमानानि भवन्ति। अर्थात् मिथुनतुल्यं कर्कस्य, वृषतुल्यं सिंहस्य, मेषतुल्यं कन्यायाः मानानि भवन्तीति। अत्र कर्कादि राशित्रयाणां निरक्षोदयासुषु व्युत्क्रमेण चरखण्डानां योजनेन कर्कसिंहकन्याराशीनां सोदयासवः प्राप्यन्ते। एवं प्रकारेण मेषादि षड्राशीनां सोदयासु ज्ञानं जायते। एतानि एव सोदयासु मानानि विक्रमेण तुलादि षड्राशीनामपि सोदयासु मानानि भवन्ति। अनेन प्रकारेण किं भवति यत् कन्यायाः मानमेव तुलायाः, सिंहस्य मानमेव वृश्चिकस्य, कर्कस्य मानमेव धनुषः मानं भवति। एवमेव अवशिष्टानां राशित्रयाणां मानानि अपि अवगन्तव्यानि। अयो मित्राणि सूत्रस्यास्य कोपपत्तिः वर्तते शृण्वन्तु। वस्तुतः यथा उक्तं वर्तते मेषोदयासु ज्यायाः साधनं तु पूर्वसूत्रानुसारेण अत्र क्रियते। अर्थात् मेषान्तद्विज्यायां परमालपद्विज्या लभ्यते तथा एकराशिज्यायां किमिति। अत्र सूत्रेऽस्मिन् मानोत्थापनं चेत् क्रियते तदा एक षट् शून्य चतुःकला मानं समायाति। अस्याः प्राप्तमेषोदयासु ज्यायाः चापं पूर्वपाठेषु पठितरीत्यम् अनुसारेण सप्तत्यधिक षोडशशतकला परिमितं प्राप्यते। अतः मेषोदयासु मानं सप्तत्यधिक षोडशशतकलामितं भवति। तदनन्तरं वृषोदयासु मानम् अनेनैव प्रकारेण समागच्छति। तदनन्तरं मिथुनोदयासु मानम् अत्र आचार्येण एकनवत्रिपञ्चमितं पठितं वर्तते। अतः पठितनिरक्षोदयमानानि एवं रूपेण उत्पद्यन्ते। अत्र नाडीक्रान्तिवृत्तयोः सम्पातस्थानात् राशित्र्यान्तरे तयोः अन्तरं परमं भवति। अतः सायनमिथुनान्ते धनुरन्ते च क्रान्तेः मानं परमं भवति इदं सर्वे जानन्ति। ततः परमक्रान्तिस्थानात् उभयत्रापि क्रान्तेः सममेव उपचयो अपचयो भवति। अतः मिथुनशमः कर्कः, वृषशमः सिंहः, मेषतुल्या कन्या च भवति। एवं प्रकारेण मेषादयः त्रयः राशयः एव व्यस्ताः, कर्कादयः त्रयः राशयः भवन्ति। यतो हि ध्रुवप्रोतवृत्तम् अहोरात्रवृत्तेषु लम्बरूपं भवति, अतः अहोरात्रवृत्तक्रान्तिवृत्तयोः योगरूपाणां वृत्तद्वयस्थानां पूर्णज्यासूत्राणां मिथुनान्तध्रुवप्रोतेन तुल्यभागद्वयं जायते। तेन मिथुनान्तात् उभयत्रापि राशिभागमानं समानमेव उचितमेव वर्तते। तथा च निरक्षदेशेषु चरोत्पत्तिः न भवति।
अतः तत्र चराभावात् सर्वेषां राशीनां स्वस्व कालेनैव उदयः भवति। अन्यत्र तु भिन्ना स्थिति भवति, तत्र स्वनिरक्ष उन्मण्डलयोः अन्तररूपेण चरखण्डकालेन निरक्षराशिदेयासः अन्तरिताः भवन्ति। नाडीक्रान्तिवृत्तयोः योगरूपः मेषादिबिन्दुः तु क्षितिजोन्मण्डलयोः सम्पातस्थाने किं भवति यत् स्वक्षितिज निरक्षक्षितिजयोः तुल्यकालमेव उद्गच्छन्ति। किन्तु मेषान्तादिबिन्दवः प्रथमं तु स्वक्षितिजे तदनन्तरं निरक्षक्षितिजे च उद्गच्छन्ति। अतः स्वक्षितिज निरक्षक्षितिजयोः अन्तररूपेण चरखण्डकालेन हीनः निरक्षोदयासवः स्वदेशीयोदयासवः च भवन्ति। यतोहि उत्तरगोले स्वक्षितिजं निरक्षक्षितिजात् अधस्थं भवति, तथा कर्कादिराशित्रये चरखण्डानाम् अपचीयमानत्वात् किं क्रियते यत् अस्य संशोधनं कृतेऽपि धनत्वमेव भवति। अतः कर्कटादौ चरखण्डैः युक्ता निरक्षोदयासवः सोदयासवः भवन्ति। दक्षिणगोले तु उत्तरगोलात् भिन्ना स्थितिः भवति, तत्र स्वक्षितिजस्य निरक्षक्षितिजात् उपरि स्थितित्वात् प्रथमं निरक्षक्षितिजे तुलान्तादिबिन्दवः उद्गच्छन्ति, तदनन्तरमेव स्वक्षितिजे तेषाम् उदयः जायते। अतः एवं विध स्थित्यां चरखण्डैः युक्ताः निरक्षोदयासवः सोदयासवः भवन्ति। मकरादौ तु अपचीयमानचरखण्डानां योगे कृतेऽपि अन्तरमेव भवति, अतः चरखण्डैः ऊनः निरक्षोदयासवः सोदयासवाः भवन्ति इति युक्तियुक्तमेव प्रतीयते। यतोहि महदवृत्तयोः वस्तुतः अशीत्युत्तरैकशतम् अंशान्तरे अर्थात् राशिषट्कान्तरे सम्पातः भवति, तथा च सम्पातात् नवत्यंशान्तरे नाम त्रिभान्तरे परमान्तरं भवति। एवं सम्पातात् उभयत्र प्रदेशयोः सर्वांशैः साम्यमपि भवति। अतः मेषादीनां षण्णां राशीनाम् उदयासवः एव व्यत्यासेन तुलादीनां षण्णां राशीनाम् उदयासवः भवन्ति। अर्थात् कन्याशम तुला, सिंहशमः वृश्चिकः, कर्कशमः धनु, मिथुनशमः मकरः, वृषशमः कुम्भः, मेषशमः मीनराशिश्च भवति। इदमपि युक्तियुक्तमेव भगवान् भास्करेण कथितम्। चेत् उदाहरणत्वेन अस्य संसाधनं क्रियते, तदा पश्यन्तु तावत्। अत्र काशीक्षेत्रीयाः सोदयासवः साधयन्ति। अत्र काश्यां पलभा पञ्च अङ्गुला एवं च चतुःपञ्चाशत् व्यङ्गुलात्मिका वर्तते। अनया साधितानि चरपलानि वस्तुतः सप्तपञ्चाशत् एवं च वृषस्य षड्चत्वारिंशत् एवं च मिथुनस्य ऊनविंशतिमितं वर्तते। चेद् अस्य असवात्मकं मानं यदि ज्ञायते तदा द्विचत्वारिंशत् अधिक त्रिशतं षड्सप्तत्यधिक द्विशतम् एवं च चतुर्दश अधिक एकशतं पशुमितं समायाति। पश्यन्तु तावत् अस्यां सारिण्यां यत् कीदृशं स्वरूपं वर्तते। वस्तुतः लङ्कोदयासवः वा लङ्कोदयमानानि पठितानि सन्ति, तदनन्तरं चरासूनां धनसंस्कारम् एवं च काश्यां केन प्रकारेण तेषां सोदयासवः वर्णितानि सन्ति। वस्तुतः मेषमीनयोः लङ्कोदयाशुमानं वर्तते सप्तत्यधिक षोडशशतपरिमितम्। अत्र यानि चरासवः साधितानि तदा द्विचत्वारिंशत् अधिक त्रिशतम्। इदं मानं चेत् मीनमेषयोः मानात् विशोध्यते, तदा काश्याम् अस्य सोदयमानं समायाति। अयि भो मित्राणि, अनेन प्रकारेण अत्र द्वादशराशीनां लङ्कोदयमानं तथा च सोदयमानानि अपि पठितानि सन्ति। वस्तुतः पाठस्यास्य चेत् सारांशरूपेण अध्ययनस्य इच्छा वर्तते, तर्हि सावधानतया शृण्वताम्। राशीनाम् उदयासवः राश्युदयासवः भवन्ति। एते राश्युदयासवः निरक्षस्वदेशभेदेन द्विधा भवति। निरक्षदेशीया उदयः निरक्ष राश्युदयासवः, स्वदेशीयाश्च उदयासवः स्वदेशोदयासवः भवन्ति। स्वराश्युदयासूनां मान्साधनार्थं निरक्षराश्युदयासवः
पलभा चरखंडाश्च आवश्यकाः भवन्ति। इष्टस्थानीय पलभया चरखंडानां साधनं क्रियते। चरखंडानां च धनर्ण संस्कारः निरक्षोदयासुषु क्रियते, तदा स्वराशिदियासु वा प्राप्यन्ते। राशीनां क्रांतिवृत्तीय विभागस्तु तुल्यः 30 अंशात्मकः भवति, तथापि तेषां राशिदयासु मानानि विभिन्नानि भवन्ति। इत्यनेन प्रकारेण पाठस्यास्य परिपूर्तिः अत्रैव भवति। इत्युक्त्वा प्रणमामि विरमामि। जयतु संस्कृतं, जयतु भारतम्।